जगद्वन्द्ये सङ्ग्रामे जयदायिनी प्रसीद विजयं देहि कात्यायनी नमोऽस्तुते। सर्वशक्तिमये दुष्ट रिपुनिग्रहकारिणी दुष्टजृम्भिणि सङ्ग्रामे जयं देहि नमोऽस्तुते। त्वमेका परमा शक्तिः सर्वभूतेष्वस्थिता दुष्टासंहर सङ्ग्रामे जयं देहि नमोऽस्तुते। भक्षणकारिणी प्रपन्नार्तिहरे युद्धे जयं देहि नमोऽस्तुते। खट्वाङ्गासिकरे मुण्डमाल्याद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेषु तेषां दुःखहरा भव। पंकजादैन्यं नमस्ते शरणप्रिये विनाशाय रणे शत्रून् जयं देहि नमोऽस्तुते। अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्य चरिते चिन्त्ये जयं देहि नमोऽस्तुते। ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तुते। महिषासुरप्रिये सङ्ख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्या